युक्रेनदेशे संकटापन्नानां भारतीयानां ससुरक्षं स्वदेश प्रत्यावर्तनाय गंगा इत्याख्यम् अभियानं युद्धस्तरे प्रवर्ततेतरां नागरिकान् स्वीकृत्य विशेषविमानानि दिल्ल्यां प्राप्नुवन्ति। भारतीयसैन्यबलस्य एकं विमानं C-17 विमानं च स्लोवाकिया पोलैण्डतः 400 भारतीयान् स्वीकृत्य हिण्डन वायुस्थानके सम्प्राप्तवत्। यूक्रेने विस्फोटाचरणं ज़ापोरिज़िया इत्याख्ये परमाणु संयंत्रे रूसाधिकारानन्तरं संयुक्तराष्ट्रसुरक्षा परिषदः विशेषोपवेशने भारतेन उक्तं परमाणु सुविधानां सुरक्षायै सुरक्षा सुनिश्चितीकरणं च महदावश्यकम्। रूसदेश ज्ञात्वा लोकापवाद परां वार्ताः प्रसारयितुं 15 वर्षात्मकः कारावासपरं नूतनं विशेषविधेयकं पारितवान्। बीबीसी द्वारा रूसस्य वार्ता प्रसारणम् अवरुद्धम्। अपरतः फेसबुक, बीबीसी, ड्यूश वेले समेत्य विभिन्नपटलानि अवरुद्धानि। उत्तरप्रदेश विधानसभायाः सप्तमे अन्तिमे च चरणे निर्वाचनार्थम् अद्य वर्तते अन्तिमं दिनम्। प्रधानमन्त्री नरेन्द्र मोदी अद्य वाराणस्यां करिष्यति जनसभा। अपरतः मणिपुर विधानसभायै अद्य द्वितीयम् अन्तिमं च चरणं प्रवर्तते। 22 आसनेषु मतदानम् आरब्धम्। अपि च क्रीडावार्तायाम् ऑस्ट्रेलिया देशीयौ द्वौ सुख्यातौ क्रिकेट क्रीडकौ शेन वॉर्न रोडनी मार्श च निधनम् उपगतौ। हृदयाघातेन थाईलैंड देशे मृतः शेन वॉर्न रोडनी अपि हृदयाघातं सम्मुखीकृतवान् आसीत्। मोहाली निकषस्पर्धायाः अद्य द्वितीयं दिनं। स्पर्धायाः प्रथमे दिवसे भारतेन ऋषभ पन्तस्य 96 धावनाङ्कानां बले 6 क्रीडकानां हानि पुरस्सरं 57+300 धावनाङ्काः अधिगताः। अभिवादये, अहमस्मि रचा। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः विस्तरेण। भारतीय नागरिकाणां ससुरक्षं स्वदेशं प्रत्यागमनाय गंगा इत्याख्यम् अभियानं युद्धस्तरे प्रवर्ततेतराम्। प्रशासनं यूक्रेन देशात् स्वीय नागरिकान् स्वदेशं प्रत्यावर्तितुं सर्वसम्भव प्रयासं कुरुते। भारतीय जनान् यूक्रेनतः निष्कासयितुं भारतीय वायुसैन्यबलस्य C-17 ग्लोबमास्टर इत्याख्यं विमानं संलग्नमस्ति। अत्रान्तरे स्लोवाकियातः 9,200 संख्याकान् भारतीयान् स्वीकृत्य C-17 ग्लोबमास्टर इत्याख्यं विमानम् अचिरमेव हिण्डन वायुसैन्यस्थात्रे सम्प्राप्तवत्। तत्रैव पोलैण्डतः 200 भारतीयान् समेत्य अतोपि एकं विमानं हिण्डन वायुसैन्यस्थात्रे सम्प्राप्तवत्। रक्षा राज्यमन्त्री अजय भट्टः छात्राणां स्वागतं व्याहरत्। युद्धग्रस्तात् यूक्रेन देशात् भारतीयानां ससुरक्षं स्वदेशं प्रत्यानेतुं भारतीयः प्रयासः प्रवर्ततेतराम्। विदेश मन्त्रालयः समसूचयत् यत् मार्च मासस्य तृतीय दिवसं यावत् 45,200 संख्याकाः भारतीयाः रोमानिया देशात् ससुरक्षं विमोचिताः। सर्वैः छात्रैः प्रधानमन्त्रिणे नरेन्द्र मोदिने भारतीय वायुसैन्य बलाय, भारतीय दूतावासाय च धन्यवादः प्रकटितः। स्लोवाकिया देशात् भारतीयाः नागरिकाः स्वदेशं प्रत्यानीयन्ते। यूक्रेन देशे संकटापन्नान् भारतीयान् निष्कासयितुं भारतीयं प्रशासनं कीदृशं प्रयासं कुरुते इत्येतत् विषये जानीमः स्लोवाकिया स्थिते भारतीय राजदूतेन वनलाल हुमात्तः। सः उक्तवान् यत् सीम्नि सम्प्राप्तेभ्यः भारतीयेभ्यः स्लोवाकिया स्थितः दूतावासः विशेष व्यवस्थां कुरुते, येन हि स्वदेशं प्राप्तेभ्यः भारतीयेभ्यः न किमपि कष्टं भवेत्। Well, yes, it's been an enormous challenging task for us, for anybody really. But we have been doing our best, and we have been able to send off 3 flights, and another one, an Indian Air Force plane is leaving in a few minutes from now. This will be the 4th, and we are expecting some more flights to go.
When they reach the border crossing point, they really don't face any problem there, excepting the congestion and of course, it's not a very quick process, processing their documents and looking at their papers. So that took quite some time. Must be very frustrating for those who were waiting in the cold, in the very extreme cold weather there. But once they crossed the border, we have managed to arrange transport buses for them, waiting for them. Sometimes, well, the students also have to wait for some time there. And then we managed to get hotel rooms and other makeshift accommodations for them. So we have been able to manage that much, and we provide them food and other necessary things. It's not a comfort, but at least in this situation, that's the best that is available in a small place, a small country like Slovakia, and then they're in the border areas where facilities are even scarce. संयुक्त राष्ट्र सुरक्षा परिषदि भारतस्य स्थायी प्रतिनिधिः टी.एस. तिरुमूर्तिः सबलं प्रत्यपादयत् यत् भारतं परमाणु सुरक्षां सुनिश्चेतुं सर्वोच्च महत्त्वं विदधाति, यतो हि परमाणु सुविधा सम्बद्धस्याः कस्याः अपि दुर्घटनायाः दुष्परिणामः अतीव दुष्करं भवितुम् अर्हन्ति. An immediate cessation of violence and end to all hostilities are essential. We continue to carefully follow the developments regarding the safety and security of Ukraine's nuclear power reactors and facilities. India attaches the highest importance to ensuring safety and security of nuclear facilities, as any accident involving the nuclear facilities may have severe consequences for public health and the environment. India accords the highest priority to the discharge by the IAEA of its safeguards and monitoring activities in accordance with its statute in an effective, non-discriminatory and efficient manner. We have also noted the latest information available with regard to the nuclear power plants and facilities in Ukraine, including today's updates provided by the DG IAEA on the current situation. रूस देशः ज्ञात्वा एव लोकापवादपरां वार्ताः प्रसारयितुं 15 वर्षात्मकः कारावासपरं नूतनं विशेषविधेयकं पारितवान्. बीबीसी द्वारा रूसस्य वार्ता प्रसारणम् अवरुद्धम्. अपरतः सामाजिक सञ्चारपटलानि फेसबुक, बीबीसी ड्यूश वेले समेत्य विभिन्न पटलानि अवरुद्धानि. फेसबुक, ट्विटर, यूट्यूब चेत्यादि प्रतिबन्धितानि. उत्तर पूर्वीय विधानसभा निर्वाचनस्य द्वितीयम् अन्तिमचरणात्मकं च मतदानं प्रारभत. मतदानं प्रातः 7 वादनात् सायं 4 वादनं यावत् समनुष्ठास्यते. अस्मिन् द्वितीये अन्तिमे च चरणे 10 जनपदानां 22 विधानसभासनानां कृते मतदानं भवति, यस्मिन् महिलाद्वयं समेत्य 92 प्रत्याशिनां निर्वाचनपरस्य भाग्यस्य निर्णयः भविष्यति. अनेन सहैव 5 विधानसभासनानां 12 मतदानकेन्द्रेषु अद्य पुनः मतदानं विधीयते. भाजपा दलस्य 22, कांग्रेस दलस्य 18, एनपीपी एनपीएफ दलाभ्यां 10 आसनेषु प्रत्याशिनः समुद्घोषिताः सन्ति. मतदानकेन्द्रेषु सर्वाः सज्जाः सम्पूरिताः सन्ति, तथा च कोविड रोधी नियमानाम् अनुपालनपूर्वकं व्यवस्थाः सम्पादिताः. सर्वेषु मतदानकेन्द्रेषु पर्याप्त संख्यायाम् अर्धसैन्यबलानि संस्थापितानि. उत्तरप्रदेशे विधानसभा निर्वाचनस्य 7 अन्तिमस्य च चरणस्य प्रचाराय अद्य अन्तिमः दिवसः वर्तते. निर्वाचनप्रचारम् अद्य सायंकाले समाप्तं याति. सर्वैः राजनीतिकदलैः प्रचाराभियानं तीव्रीकृतं. सर्वेषां दलानां मुख्य प्रचारकाः सर्वात्मना प्रचारं कुर्वन्ति. सप्तमे चरणे 54 आसनेषु मतदानम् अस्मिन् मासे 7 दिनाङ्के भविष्यति. प्रधानमन्त्री नरेन्द्र मोदी उत्तरप्रदेशे स्वीय संसदीय क्षेत्रे वाराणस्यां कैंट इति रेलस्थानकस्य निरीक्षणं कृतवान्. असौ तत्र उपस्थिताधिकारिभिः समं वार्ताम् अपि कृतवान्. प्रधानमन्त्री नरेन्द्र मोदी उत्तरप्रदेशे काशीनगरस्य खिड़किया घट्टस्य निरीक्षणं कृतवान्.
प्रधानमंत्री नरेंद्र मोदी स्वीये संसदीय क्षेत्रे एकस्मिन् आपणे चायपानं कृतवान्। असौ काश्याः सुख्याते 80 घट्टात् किञ्चित् दूरं यावत् पप्पू चायापणम् इति नाम्ना सुख्याते आपणे चायपानं कृतवान्। अवधेयास्पदमस्ति यत् प्रधानमंत्री मोदी ह्यः काश्यां स्वीये नैर्वाचनिक मार्गप्रदर्शनावधौ तत्र चायपानं कृतवान्। रेलमंत्री अश्विनी वैष्णवः उक्तवान् यत् रेल दुर्घटनाः अपाकर्तुं स्वदेशे विकसित कवच प्रणाल्यै परीक्षणं साफल्येन जातम्। I am very confident about this technology. We have full faith in Prime Minister's vision. We have full faith in our engineers' capability. So it was a great experience. Future plans are to roll it out very rapidly. This year 2,000 kilometers, and in the coming years we should be doing 4,000, 5,000 kilometers every year, and we should also be exporting this technology to many other countries. Exports will happen in 5 to 6 years time frame once this technology is proven on about 10,000 kilometers. I also want to tell you that this is a SIL 4 certified. SIL 4 is the highest level of safety. भारतं संयुक्त राष्ट्रे श्रीलंका प्रशासने प्रान्तीय परिषदानां निर्वाचनं शीघ्रमेव समनुष्ठातुम् अयाचत। संयुक्त राष्ट्रे भारतस्य राजदूतः इन्द्रामणिः पाण्डे उक्तवान् यत् श्रीलंका प्रशासनं शक्त्याः हस्तान्तरण सम्बद्धं स्वीयानि वचनानि पालयेत्। भारतं सर्वदा श्रीलंकायां तमिल समुदायस्य सुरक्षां हितसम्बद्धं चालक्ष्य स्वीयं स्वरम् उद्घोषयत्। श्रीलंकायां तमिलजनेभ्यः समानता, न्यायः, शान्तिः, सम्मानं चेत्यादि पूर्वकं जीवनाधिकारः भवेत्। ऑस्ट्रेलिया देशीयः सुख्यातः क्रिकेट क्रीडकः शेन वॉर्न इत्यसौ ह्यः निधनम् उपगतः। 52 वर्षीयः असौ हृदयाघातं सम्मुखीकृतवान्। वॉर्न इत्यस्य प्रबन्धदलानुसारं थाईलैंड देशे तदीयं निधनं जातम्। अवधेयास्पदमस्ति यत् शेन वॉर्न गतशताब्दस्य 95 वर्षेभ्यः अस्य शताब्दस्य 7 वर्षं यावत् ऑस्ट्रेलिया देशाय 45 संख्याकाः निकषस्पर्धाः तथा च 94 संख्याकाः एकदिवसीय क्रिकेट स्पर्धाः क्रीडितवान्, यासु असौ 1,100 संख्याकान् क्रीडकान् क्रीडातः बहिष्कृतवान्। ऑस्ट्रेलिया देशीयः पूर्व क्रीडकः रॉडनी मार्शः अपि निधनम् उपगतः। असौ 74 वर्षीयः आसीत्। असौ ऑस्ट्रेलिया देशाय 45 संख्याकाः स्पर्धाः क्रीडितवान् आसीत्। असौ एक सप्ताह पूर्वं हृदयाघातं सम्मुखीकृतवान् आसीत्। प्रियाः दर्शकाः, वार्तावली इति संस्कृत साप्ताहिक पत्रिकायाः प्रसारणम् अद्य सायं 6 वादने भविष्यति। एतस्याः पुनः प्रसारणं श्वः प्रातः काले 7:30 वादने भविता। ओडिशा राज्ये बेरहामपुर नाम स्थाने अथ पुर्यामपि वेदपाठशालाद्वयं शोभतेतराम्। सङ्गणकार्थं किम् अपेक्षितं? नियमाः तत्र पूर्णरूपेण संस्कृताः स्युः, संस्कृता इति परिष्कृताः स्युः। नियमे कापि त्रुटिः न स्यात्। यतोहि यन्त्रं सङ्गणकं किम् अस्ति? यन्त्रम् अस्ति। यन्त्रं यद् वयं वदिष्यामः तत् यन्त्रम् अवगम्यते। चलते चलते एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्। भाजपा का संकल्प है किसानों को सिंचाई के लिए मुफ्त बिजली। फिर से कमल का बटन दबाएं, भाजपा को जिताएं। क्या शर्मा रहा है? दांत खाज खुजली है, हमें भी होती है। मुझे दादी ने दिया और बोली जालिम लोगों पर पड़े भारी। जालिम लोशन है पुराना खिलाड़ी। जालिम लोशन